भगवान सूर्य का यह चमत्कारी मंत्र एक बार भी बजाकर सुन लिया तो करोड़ों का धन दौलत रोज आने लगेगा और गरीबी तुरंत खत्म होगी। क्योंकि सूर्य देव वो देवता हैं जिन्हें सभी 9 ग्रहों का राजा माना गया है, जिनके तेज से पूरी सृष्टि चलती है और जब वो कृपा करते हैं तो सोया भाग्य भी जाग उठता है। और यही चमत्कारी मंत्र उनकी कृपा को घर में स्थापित करने का चमत्कारी माध्यम है। भक्तों, यह मंत्र इतना शक्तिशाली है कि सुनते ही रुके हुए काम चलने लगते हैं, रोजगार के अवसर बढ़ते हैं और सबसे बड़ी बात यह है कि आपके जीवन में हर दिशा से यह मंत्र पैसा खींच कर लाता है। आपको जब भी मौका मिले भगवान सूर्य का ध्यान करते हुए संख्या के अनुसार इस मंत्र उच्चारण पाठ को पूरा 108 बार सुने। एक बार सुनते ही आपकी सभी मनोकामनाएं पूर्ण होने लगेगी। भक्तों, आप खुद महसूस करेंगे कि कैसे कुछ ही दिनों में आपकी आर्थिक स्थिति बदलने लगी है। इस मंत्र का असर आपको खुद चौंका देगा। सच्चे मन से पूरा श्रवण कीजिए और फिर देखिए सूर्यदेव की वो कृपा जो आपके घर को लक्ष्मी से भर देगी। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातम्। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्रीसम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं। कराभ्यां वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। सुवर्णां सुयुक्तं सुवर्चस्वमण्डे सदा भक्तचिन्ताप्रदं भावदातं कराभ्यं वहन्तं स्वर्णसम्पत्करं तं नमामि प्रभुं तेजसां मूर्तिरूपम्। ॐ ह्रीं भानवे श्री सम्पद्वर्धकाय मम गृहे लक्ष्मीं कुरु स्वाहा। अगर आप चाहते हैं कि यह प्रभाव जीवन भर आपके ऊपर बना रहे तो आप चिंताओं से मुक्त होकर सही कर्म करते रहें और नियम अनुसार इस मंत्र पाठ को 11 से 21 दिन तक जरूर सुनें। वीडियो को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी एक बार जरूर बजाएं, क्योंकि जब सूर्यदेव कृपा करते हैं तो अंधकार नहीं टिकता, केवल उजाला, वैभव और विजय शेष रह जाते हैं।